सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांतिः। ओम शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। ओम सर्वमंगलमांगल्यं वरेण्यं वरदं शुभं नारायणं नमस्कृत्य सर्वकर्माणि कारयेत्। ओमाप्यायन्तु ममाङ्गानि वाक्प्राणश्चक्षुश्रोत्रमथो बलमिन्द्रियाणि च सर्वाणि सर्वं ब्रह्मोपनिषदं माहं ब्रह्म निराकुर्यां मा ब्रह्म निराकरोत्। अनिराकरणमस्त्वनिराकरणं मे अस्तु तदात्मनि निरतेय उपनिषत्सु धर्माः ते मयि सन्तु। ओम प्रधान साधार विकल्प सत्ता स्वभाव भावाद्भुवनत्रयस्य सा विद्या व्यक्तमपि हमाया ज्योतिः परा पान्तु जगन्ति नित्यं तेजस्वरूप श्री दुर्गायै नमः। ताचमनं केशवाय स्वाहा नारायण माधवाय गोविंदाय नमः। अत अंतर्बाह्य शुद्धि। ओम तद्विश्व सदा पश्यन्ति सूरयः दिवीव चक्षुराततम्।
ओम अपवित्रः पवित्रो वा सर्वावस्थांगतोऽपि वा यत्स्मरेत् पुण्डरीकाक्षं स बाह्याभ्यन्तरशुचिः। पवित्रधारणं पवित्रस्थो वैष्णव्यो सवितरो पुनाम्यच्छितेन पवित्रेण पूजते तस्य ते पवित्रपदे पवित्रपूतस्य यत्कामपुनेतच्चक्यं तस्मात् नित्यकर्मानुष्ठानयोग्यता सिद्ध्यर्थं पवित्रं धारयामि। अथ तीर्थनिर्मितिः। ओम गंगे च यमुने चैव गोदावरी सरस्वती नर्मदे सिंधु कावेरी जलेस्मिन् सन्निधिं कुरु। आसन शुद्धि ओमस्य आसनोपवेशन महामंत्रस्य मेरुपृष्ठ ऋषि सुतलं चंद कुर्मो देवता आसनोपवेशने विनियोगः। ओम पृथ्वीत्वया धृता लोका देवी त्वं विष्णुना धृता त्वं च धारय मां देवी पवित्रं कुरु चासनं। गुरुपंक्ति प्रणामः। ओम सदाशिवसमारंभां शंकराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करं समस्तजनकल्याणे निरतं करुणामयं नमामि चिन्मयं देवं सद्गुरुं ब्रह्मविद्वरम्। ओम ऐं गुरुभ्यो नमः ऐं परमगुरुभ्यो नमः ऐं परात्परगुरुभ्यो नमः ऐं परमेष्ठिगुरुभ्यो नमः ओम गणपते नमः ओम श्री शंकर भगवत्पादाय स्वामिने नमः। घंटापूजनम् श्री नंदिकेश्वराय नमः। जयध्वनि मंत्र मातृकाभ्य स्वाहा। ओम आगमार्थं तु देवानां गमनार्थं तु रक्षसां कुर्वे घंटारवं तत्र देवता स्वान्लक्षणं भूतावसरणं ओम अपसर्पन्तु ते भूताय भूताविभूतम् भूताविघ्नकर्तारभ्ये तिष्ठन्तु सुवासिनः उत्तिष्ठन्तु भूतपिशाचाय ओम भारत एतेषां विरोधेन ब्रह्मकर्मसमारभे दिग्बन्धः। ओम भूर्भुवस्वरोमिति दिग्बन्धः। प्राणायामः। आत्मपूजनम् ओम देहो देवालय प्रोक्तो जीवो देव सनातन वेदाज्ञान निर्माल्यम सोहम भावेन पूजयेत्। अथ पूजा संकल्पः। ओम विष्णु ओम विष्णु ओम विष्णु ओम अद्य श्री महाविष्णुराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीय परार्धे श्वेतवराह कल्पे वैवस्वत मन्वन्तरे अष्टाविंशतितमे कलियुगे प्रथमे पादे जम्बूद्वीपे भारतवर्षे भरतखण्डे सुमेरोः दक्षिणपार्श्वे आर्यावर्तान्तर्गत पुण्यक्षेत्रे श्री परशुराम क्षेत्रे आदिशंकर निलये धर्मशास्त्र स्वामी सन्निधौ प्रभवाद षष्टि संवत्सराणां मध्ये अस्मिन् वर्तमाने व्यावहारिके शार्वरी नाम संवत्सरे उत्तरायणे वसंत ऋतौ वैशाख मासे शुक्लपक्षे पंचमी शुभतिथौ आर्द्रा नक्षत्रयुक्तायां मंगलवासरयुक्तायां शुभयोग शुभकरणादि सकलगुण विशेषण विशिष्टायां अस्यां शुभतिथौ सीमाजानी हिमांशुजानी इत्यस्य विश्वनाथ कर्रा इत्यस्य श्री अरविंद श्रीमती मीना माथुरित्येतां भाव्य त्रिवेदी इत्यस्य सुनील अय्यप्पान्कुट्टी इत्यस्य अनिल नक्षत्रे जातस्य मुख्यजमानानां दर्शनी भट्ट इत्यायाः रजपूत इत्यस्य प्रिया गोपी इत्यस्य गौरीशुभी इत्यस्य मृगशीर्षं नक्षत्रे अरुण रत्नम इत्यस्य रेवती नक्षत्रे जातस्य चेतन चंद्रशेखर इत्यस्य वृश्चिक नक्षत्रे जातस्य विनायक निगुडकर इत्यस्य कौशिक नक्षत्रे जातस्य लाजू चंद्रा इत्यायाः रानू रामराज इत्यायाः उत्तराषाढ़ा नक्षत्रे जातायाः जयशीला गुहा इत्यायाः मूल नक्षत्रे जातायाः पार्थो गुहा इत्यस्य मगा नक्षत्रे जातस्य टीके भास्कर इत्यस्य श्रवण नक्षत्रे जातायाः शोभा भास्कर इत्यायाः रंजोद सिंह कालरा इत्यायाः
मोहन मुराई गडोदिया इत्यायः जेउषा इत्यस्य हस्तनक्षत्रे जातस्य किशोरमल्लपुर इत्यस्य ओम सर्वेषां क्षेम स्थैर्य वीर्य विजय आयुः आरोग्य ऐश्वर्य अभिवृद्ध्यर्थं श्रद्धा भक्ति ज्ञान वैराग्य सिद्ध्यर्थं विद्या विनय प्राप्त्यर्थं धर्म अर्थ काम मोक्ष चतुर्विध फलपुरुषार्थ सिद्ध्यर्थं स्वस्व गुरुचरणेषु इष्टदेवताचरणेषु निष्कलंक निष्कपट भक्ति सिद्ध्यर्थं चिन्मय संस्थायाः सर्वतोपरि अभिवृद्ध्यर्थं कोरोना महाव्याधि निवारणार्थं श्री शंकर भगवत्पादाचार्य स्वामिनः षोडशोपचार पूजां करिष्ये। ओम संकल्पिताः भक्ति ज्ञानोदयाय अयमारंभः शुभाय भवतु। ओम गणानां त्वा गणपतिगं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन् साधनम्। ओम श्री महागणपतये नमः। ध्यानम् ओम वेदानाम् आगमानां परमजलनिधिं सर्वविज्ञानपूर्णं वेदान्तार्थप्रमाणक्षममौलरुचिं भानुवत्वान्तनाशं शिष्टैः शिष्यैः समेतं निरवधिसुखदज्ञानदातारमीशं वन्दे श्रीमद्गुरूणां परमं शङ्करं पूज्यपादम्। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पाद शंकरं लोकशंकरम्। ध्यायामि ओम श्री शंकर भगवत्पादाचार्य स्वामिने नमः। आवाहयामि ओम श्री शंकर भगवत्पादाचार्य स्वामी भगवन् इहागच्छ इहागच्छ यतिष्ठ यतिष्ठ यसन्निधे यसन्निधे यसन्निरुद्धस्व यसन्निरुद्धस्व यसम्मुखी भव अवगुण्ठितो भव प्रसन्नो भव वरदो भव अभयदो भव सर्वाभीष्टप्रदायको भव। स्वामिन् सर्वजगन्नाथ यावत् पूजावसानकं तावत् त्वं प्रीतिभावेन लिङ्गेऽस्मिन् सन्निधो भव। भगवत्पादाचार्य स्वामिने नमः। पादयोः पाद्यं समर्पयामि। आसनम् ओम श्री शंकर भगवत्पादाचार्य स्वामिने नमः। स्नार्थे पुष्पं समर्पयामि। ओम श्री शंकर भगवत्पादाचार्य पादयोः पाद्यं समर्पयामि। ओम श्री शंकर भगवत्पादाचार्य स्वामिने नमः। हस्तयोः अर्घ्यं समर्पयामि। ओम श्री शंकर भगवत्पादाचार्य स्वामिने नमः। मुखे आचमनं समर्पयामि। ओम श्री शंकर भगवत्पादाचार्य स्वामिने नमः। स्नपयामि। अभिषेक मंडपे आगम्यताम्। अभिषेक मंडपे आवाहयामि। प्रतिष्ठापयामि। पूजयामि। मिल्क अबिन मिल्क अभिषेकः। ओम नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यंबकाय त्रिपुरांतकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकंठाय मृत्युंजयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम्
उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ओम सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदगं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वस्येषानः यदन्नेनातिरोहति एतावानस्य महिमा अतोऽज्यायागश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्वौदयत्पुरुषः पादोऽस्येहाभवात् पुनः ततो विश्वं व्यक्रामत शासनानशने अभि तस्माद् विराड जायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीदाज्यं ग्रीष्म इद्मः शरद्दविः सप्तास्यासन् परिदयः त्रिसप्तः समिदः कृताः देवा यद्यज्ञं तन्वानाः पुरुषं पशुं तै यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयज साध्यार्षयश्चये तस्माद् यज्ञात् सर्वहुतः संवृतं प्रषदाज्यं पशुगस्तागश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्चये तस्माद् यज्ञात् सर्वहुतः ऋचस्सामानि जज्ञिरे छन्दागंसि जज्ञिरे तस्मात् यजुस्तस्मादजायत तस्मादश्वा अजायन्त एकेचो भयादतः यद्मिरे तस्मात् जाता अजावयः यत्पुरुषं व्यददुः व्यतिदावकल्पयन् मुखं किमस्य कौ बाहु कावूरूपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरू तदस्य यद्वैश्यः पद्भ्यागं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षो सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णोद्यौ समवर्तत पद्भ्यां भूमिर्दिशश्रोत्रात् तथा लोकागम अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः कृत्वाभिवदन् यदास्ते धात्वा पुरस्ताद्यमुदा जहार शक्रः प्रविद्वान् प्रदिशश्चतस्रः तमेवं विद्वान् अमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सचन्ते यत्र पूर्वे साध्या सन्ति देवाः ओमभ्यः पृथ्वीयशाश्च विश्वकर्मणः समवर्तताधि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वान् अमृत इह भवति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्त अजायमानो जायते तस्य धीराः परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वशे रीष्यते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि अश्विनौ व्याप्तम् इष्टं मनिषाण अमुं मनिषाण सर्वं मनिषाण ओम शांति शांति शांति। अभिषिञ्चामि अभिषेकानन्तरम् आचमनं समर्पयामि। ओम श्री शंकर भगवत्पादाचार्य स्वामिने नमः। उद्वर्तयामि वस्त्रं ओम श्री शंकर भगवत्पादाचार्य स्वामिने नमः। काषायाम्बरं समर्पयामि। श्री शंकर भगवत्पादाचार्य स्वामिने नमः। आभूषणानि समर्पयामि।
ओम श्री शंकर भगवत्पादाचार्य स्वामिने नमः। भस्म रक्षां धारयामि। ओम श्री शंकर भगवत्पादाचार्य स्वामिने नमः। दिव्य परिमलगंधान् धारयामि। ओम श्री शंकर भगवत्पादाचार्य स्वामिने नमः। गंधस्योपरि हरिद्रा कुंकुमं समर्पयामि। ओम श्री शंकर भगवत्पादाचार्य स्वामिने नमः। अक्षतैः पूजयामि। श्री शंकर भगवत्पादाचार्य स्वामिने नमः। पुष्पमालां धारयामि। ओम श्री शंकर भगवत्पादाचार्य स्वामिने नमः। पुष्पैः पूजयामि। अतः श्री शंकराचार्य स्वामिना अष्टोत्तरशतनामावलिः। यजमानाः अर्चना यजमानाः दर्शन कुमार परिवार इत्यस्य केतकी इत्यायाः सुशील गर्गनक्षत्रे जातस्य सुशील छावचर्या महेंद्र कुमार इत्यस्य प्रमलता इत्यायाः विशाल छावचर्या इत्यस्य कीर्ति छावचर्या इत्यायाः श्रीष्मा कृष्णन इत्यायाः वेंकटेश मुरुगन इत्यस्य जी दामोदरन श्रीदेवी इत्यस्य वेंकट ब्रह्मचारी वेंकट चैतन्य इत्यस्य डॉक्टर मनोज कुमार खुराना इत्यस्य पूर्व भाद्रपदे नक्षत्रे जातस्य उपेंद्र बालिका इत्यस्य नरसिंह विशारपट्टग इत्यस्य अनुराधा नक्षत्रे जातस्य चैतन्य गोपालापट्टी इत्यस्य रेवती नक्षत्रे जातस्य रघु ग्रंथिगे इत्यस्य रेवती नक्षत्रे जातस्य प्रह्लाद चौक इत्यस्य रोहिणी नक्षत्रे जातस्य अक्षय कोणगरी इत्यस्य रघुनाथम मेदेहल इत्यस्य श्रवण नक्षत्रे जातस्य रामप्रसाद इत्यस्य दिवाकर पुराणिक इत्यस्य उत्तरम नक्षत्रे जातस्य सनलित्याय उत्तरषाढा नक्षत्रे जातायाः उषा लक्ष्मण इत्यायाः प्रदीप कुमार इत्यस्य अक्षय मोहरांडिकर इत्यस्य पुनर्वसु नक्षत्रे जातस्य नंदिता इत्यस्य पुष्य नक्षत्रे जातस्य के जी रमेश बाबू इत्यस्य राजेश पटेल इत्यस्य नीला राजेश पटेल इत्यायाः चित्तरा नक्षत्रे जातस्य पूषण इत्यस्य कार्तिक नक्षत्रे जातस्य कार्तिक कृष्ण ककेटल इत्यस्य उत्तरायण नक्षत्रे जातायाः अभिरामी कृष्ण ककेटल इत्यायाः पुनर्वसु नक्षत्रे जातस्य हरिवंश इत्यस्य भानुदास नंद पुरोहित्यस्य अनिवम नक्षत्रे जातायाः जाह्नवी इत्यायाः पूयम नक्षत्रे जातस्य जयदेव इत्यस्य रेवती नक्षत्रे जातस्य मनोज कुमार सिन्हा इत्यस्य पुष्य नक्षत्रे जातस्य हर्षवर्धन पंड्या इत्यस्य विशाखा नक्षत्रे जातस्य आदित्य अश्वती इत्यस्य उत्तराषाढ़ नक्षत्रे जातस्य एस गणेश इत्यस्य उत्तराताड़ी नक्षत्रे जातायाः मालिनी श्रीभाषम इत्यायाः पुनर्वसु नक्षत्रे जातस्य आर गणेशन इत्यस्य तो मारिया फातिमा पैस इत्यायाः लिब्रा गोपाल तालरेजा इत्यस्य उत्तराढ़ नक्षत्रे जातस्य एस बालकुमार इत्यस्य स्वाति नक्षत्रे जाताय वी गोपाल कृष्ण इत्यस्य उत्तर भाद्रपद नक्षत्रे जातायाः एम निर्मला कृष्णा इत्यायाः अनुराधा नक्षत्रे जातस्य श्रीकंठ बोंता इत्यस्य अश्वती नक्षत्रे जातस्य अरविंद शाह इत्यस्य विशाखा नक्षत्रे जातस्य श्रीकंठ इत्यस्य उत्तर भाद्रपद नक्षत्रे जातायाः सुभद्रा इत्यायाः एषा नक्षत्रे जातायाः ललिता देवी कोटा इत्यायाः उत्तर फाल्गुनी नक्षत्रे जातायाः श्रेया गुहा इत्यायाः पूर्व भाद्रपद नक्षत्रे जातस्य रोनीत गुहा इत्यस्य रोहिणी नक्षत्रे जातायाः पद्मजा इत्यायाः महेंद्र सिंह इत्यस्य यजमानानां सर्वतोपरि भद्रं क्षेमं भवतु। अतः श्री आदिशंकराचार्य अष्टोत्तरशतनामावलिः। ओम श्री शंकराचार्यवर्याय नमः। ओम ब्रह्मानंदप्रदायकाय नमः। ओम अज्ञानतिमिरादित्याय नमः। ओम सुज्ञानाम्बुदिचंद्रमसे नमः।
ओम वर्णाश्रम प्रतिष्ठात्रे नमः। ओम श्रीमते नमः। ओम मुक्तिप्रदायकाय नमः। ओम शिष्योपदेशनिरताय नमः। ओम भक्ताभीष्टप्रदायकाय नमः। ओम तत्त्वरहस्यज्ञाय नमः। ओम कार्याकार्यप्रबोधकाय नमः। ओम ज्ञानमुद्राञ्चितकराय नमः। ओम शिष्यवृत्तापहारकाय नमः। ओम पारिव्राजाश्रमोद्धर्त्रे नमः। ओम सर्वतन्त्रस्वतन्त्रधिये नमः। ओम अद्वैतस्थापनाचार्याय नमः। ओम साक्षात् शंकररूपभृते नमः। ओम षण्मतस्थापनाचार्याय नमः। ओम त्रयीमार्गप्रकाशकाय नमः। ओम वेदवेदान्ततत्त्वज्ञाय नमः। ओम दुर्वादिमतखण्डनाय नमः। ओम वैराग्यनिरताय नमः। ओम शान्ताय नमः। ओम संसारार्णवतारकाय नमः। ओम प्रसन्नवदनाम्भोजाय नमः। ओम परमार्थप्रकाशकाय नमः। ओम पुराणस्मृतिसारज्ञाय नमः। ओम नित्यतृप्ताय नमः। ओम महते नमः। ओम शुचये नमः। ओम नित्यानन्दाय नमः। ओम निरातंकाय नमः। ओम निस्संगाय नमः। ओम निर्मलात्मकाय नमः। ओम निर्ममाय नमः। ओम निरहंकाराय नमः। ओम विश्ववन्द्यपदाम्बुजाय नमः। ओम सत्त्वप्रधानाय नमः। ओम सद्भावाय नमः। ओम संख्यातीतगुणोज्ज्वलाय नमः। ओम अनघाय नमः। ओम सारहृदयाय नमः। ओम सुधिये नमः। ओम सारसत्त्वप्रदाय नमः। ओम सत्यात्मने नमः। ओम पुण्यशीलाय नमः। ओम सांख्ययोगविचक्षणे नमः। ओम तपोराशये नमः। ओम महातेजसे नमः। ओम गुणत्रयविभागविदे नमः। ओम कलिघ्नाय नमः। ओम कालकर्मज्ञाय नमः। ओम तमोगुणनिवारकाय नमः। ओम भगवते नमः। ओम भारतीजेत्रे नमः। ओम शारदाह्वानपण्डिताय नमः। ओम धर्माधर्म विभागज्ञाय नमः। ओम लक्ष्यभेदप्रदर्शकाय नमः। ओम नादबिन्दुकलाभिज्ञाय नमः। ओम योगिहृत्पद्मभास्कराय नमः। ओम अतीन्द्रियज्ञाननिधये नमः। ओम नित्यानित्यविवेकवते नमः। ओम चिदानन्दाय नमः। ओम चिन्मयात्मने नमः। ओम परकाय प्रवेशकृते नमः। ओम अमानुषचरित्राढ्याय नमः। ओम क्षेमदायिने नमः। ओम क्षेमकराय नमः। ओम भव्याय नमः। ओम भद्रप्रदाय नमः। ओम भूरिमहिम्ने नमः। ओम विश्वरंजकाय नमः। ओम स्वप्रकाशाय नमः। ओम सदाधाराय नमः। ओम विश्वबंधवे नमः। ओम शुभोदयाय नमः। ओम विशालकीर्तये नमः। ओम वागीशाय नमः। ओम सर्वलोकहितोत्सुकाय नमः। ओम कैलासयात्रा संप्राप्त चंद्रमौलिप्रपूजकाय नमः। ओम कांचां श्रीचक्रराजाख्येन्द्रस्थापनदक्षिताय नमः। ओम श्रीचक्रात्मकताटंकतोषिताम्बमनोरथाय नमः। ओम श्री ब्रह्मसूत्रोपनिषद्भाष्यादिग्रंथकल्पकाय नमः। ओम चतुर्दिक्चतुराम्नाय प्रतिष्ठाय नमः। ओम महामतये नमः। ओम द्विसप्ततिमतोच्छेत्रे नमः। ओम सर्वदिग्विजयप्रभवे नमः। ओम काषाय वसनोपेताय नमः। ओम भस्मोद्धूलितविग्रहाय नमः। ओम ज्ञानात्मकैकदण्डाढ्याय नमः। ओम कमण्डलुलसत्कराय नमः। ओम गुरुभूमण्डलाचार्याय नमः। ओम भगवत्पादसम्यकाय नमः। ओम व्याससन्दर्शनप्रीताय नमः। ओम ऋष्यशृङ्गपुरेश्वराय नमः। ओम सौन्दर्यलहरी मुख्य बहुस्तोत्र विधायकाय नमः। ओम चतुष्षष्टिकलाभिज्ञाय नमः। ओम ब्रह्मराक्षसमोक्षदाय नमः। ओम श्रीमन्मण्डनमिश्राख्य स्वयं पूजिताय नमः। ओम तोटकाचार्य संपूज्याय नमः। ओम पद्मपादार्चितांघ्रिकाय नमः। ओम हस्तामलकयोगीन्द्र ब्रह्मज्ञानप्रदायकाय नमः।
ओम सुरेश्वराख्य सच्चिष्य संन्यासाश्रमदायकाय नमः। ओम नृसिंह भक्ताय नमः। ओम सद्रत्नगर्भहेरंब पूजकाय नमः। ओम व्याख्या सिंहासनाधीशाय नमः। ओम जगत्पूज्याय नमः। ओम श्री जगद्गुरवे नमः। ओम श्रीमच्छंकर भगवत्पादाचार्य स्वामिने नमः। अथ धूपः। ओम भूरति भूर्वभूर्वतं भूर्वतं यो ओस्मान् भूर्वतितं भूर्भुवः वयं भूतामस्त्वं युवामात्मं वंशितमं देवभूतमस्तमस्य विधानं विदुंहस्तमात्वा मित्रस्य स्वाचक्षुषा प्रेक्षेमा भूर्मासं दिक्तामात्वा विदुष्टं वनस्पतिर्भूतो गन्धाद्यगन्धोत्तमम् आश्रय सर्वदेवानां धूपोऽयं प्रतिदृश्यताम्। ओम श्री शंकरभगवत्पादाचार्य स्वामिने नमः। धूपमाघ्रापयामि प्रदीपः। ओम उद्दीप्य स्वजातवेदोपघ्नन्यसृतिं मम वसूगं प्रमैत्यमावह जीवनं परिशोधित मानो विगुंसि जातवेदो गामस्त्वं पुरुषं जगत् अभिभ्रदन् मा परिपातय। दीपं गृहाण देवेश वर्षिष्ठमन्वितम् अंधकारे अनुष्टुभ्यमन्यानि निवर्तय। ओम श्री शंकरभगवत्पादाचार्य स्वामिने नमः। दीपं संदर्शयामि। धूपदीपानन्तरम् आचमनं समर्पयामि। पुष्पैः पूजयामि। अथ नैवेद्यम्। ओम सत्यं त्वर्थेन प्रशंसामि। अमृतोपस्तरणमसि स्वाहा। ओम नैवेद्यं गृह्यतां देव भक्तिं मे चलां कुरु। ईप्सितं मे वरं देहि नित्यतृप्त नमोस्तुते। ओम श्री शंकर भगवत्पादाचार्य स्वामिने नमः। नैवेद्यं निवेदयामि। ओम प्राणाय स्वाहा। ओम अपानाय स्वाहा। ओम व्यानाय स्वाहा। ओम स्वाहा। ओम समानाय स्वाहा। ओम ब्रह्मणे स्वाहा। श्री शंकर भगवत्पादाचार्य स्वामी। मध्ये मध्ये अमृतपानीयं समर्पयामि। शंकर भगवत्पादाचार्य स्वामी। ओम श्री शंकर भगवत्पादाचार्य स्वामिने नमः। तांबूलं निवेदयामि। ओम श्री शंकर भगवत्पादाचार्य स्वामिने नमः। हरि ओम टू ऑल। We have just completed the Mukhya Puja from the birth room of Bhagavan Adi Shankaracharya. We are so lucky that we are at least here. If not physically, then online we can be here in presence of Bhagavan Adi Shankaracharya, one of the greatest realized soul ever walked on this earth. We have completed the Shodashopachara Puja. If you wish to ask, pray to Lord Bhagavan Shankaracharya ji and ask for something, this is the time. On behalf of all,
I request, I pray to Bhagavan Shankaracharya ji to give us all a good health, prosperity and spiritual upliftment in this life. May all be blessed with divine grace and may we all realize the Supreme in this birth itself. Prasanna Pujanam. Om Shri Shankar Bhagavad Padacharya Swami Prasanno Bhava Abhayado Bhava Sarvabhishta Pradayako Bhava Mahavyako Bhava Sakshat Moksha Pradayako Bhava. अथ राजोपचार पूजनम. Abhin, sit here. Sit this side. समस्त राजोपचारार्थम तयं समर्पयामि. ओम हिरण्यगर्भगर्भस्थं हेमबीजं विभावसोः अनंत पुण्यफलदं शाश्वत शांतिं प्रयच्छ मे. ओम श्री शंकर भगवत्पादाचार्य स्वामिने नमः. सुवर्ण पुष्प दक्षिणां समर्पयामि. आरती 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 आरती. Anybody wants to sing? Arti, Arti, not this. Shankar Guru, Jaya Shankar Guru. Shankar Bhagavat Pad Shankar Guru. शंकर गुरु जय शंकर गुरु.
शंकर भगवत्पाद शंकर गुरो शंकर गुरो जय शंकर गुरो शंकर भगवत्पाद शंकर गुरो शंकर गुरो शंकर गुरो शंकर भगवत्पाद शंकर गुरो शंकर भगवत्पाद शंकर गुरो शंकर भगवत्पाद शंकर गुरो बोलिए श्री शंकराचार्य भगवान की जय। तो मंगल नीराजनम समर्पयामि। We will sing Totakashtakam when we do the Aarti. Those who know can chant.
अतिदीनमिमं परिपालय मां अहिमांशुरिवात्र विभासितो भवशङ्करदेशिकमे ओम न तत्र सूर्यो भाति न चन्द्रतारकं हेमा विद्युतो भान्तितो यमग्निः तमेव भान्तमनुभाति सर्वं तस्य भासा सर्वमिदं विभाति राजाधिराजाय प्रसह्य साहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः। बोलिए श्री शंकराचार्य भगवान की, सद्गुरुनाथ महाराज की। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां वन्दे गुरुपरम्पराम्। We are indeed blessed that today, sitting at home, we all could be in the very room or place where it is believed that Bhagwan Shankaracharya took form, took birth. We express our gratitude to the Chinmaya International Foundation at Shankara Nilayam for having
arranged this puja that sitting at home we all can participate in. I also express my gratitude to all those who, as Yajmans, have sponsored and made this possible. Bhagwan Shankaracharya saved our Vedic culture, Vedic knowledge, and re-established Sanatan Dharma in its full glory. A great master, a great yogi, a great devotee, and a great missionary who even by the age of 8 had mastered at his home the 4 Vedas. By the age of 12, mastered from his guru, Sri Govindapada, all the various shastras and knowledge traditions. And by the age of 16, had commented upon the Prastantraya, the Brahma Sutras, the major Upanishads, and the Bhagavad Gita. And after that, given the boon to live another 16 years by the age of 32, this great master traveled the length and breadth of the country and spread the knowledge of that one indivisible truth, which is the essence of the teachings of the Upanishads, bringing about unity in midst of all our diversity, taking the knowledge of Advaita, where there is no other, and therefore beyond all distinctions of jati, pati, kula, dharma, and bringing about a unity not only throughout the nation, but the message of oneness of the great rishis, philosophically, with debates, with removing of all erroneous notions and false notions that were being carried on and propagated. This great missionary made it possible for us today also to get the very essence of spiritual knowledge. How relevant it is today when the world has begun to recognize that how interconnected we are, and none of us, neither nations, neither people, nor races, are separate from each other. If we only realize that even spiritually, we are all connected in that one eternal truth. This knowledge that Bhagwan Shankaracharya propagated and dedicated his life to, from the highest debates with the greatest of all philosophers to even giving to common man the practical knowledge of this indivisible truth, this Advaita, which is not an exclusive philosophy, but it is an inclusive philosophy that shows that in midst of all diversity, there is only one eternal
truth. He not only established the very essence of this knowledge, and the expression of it is love, unity, harmony. He created places of worship because even in religion, even in the very same religion, we create so many divisions. And Bhagwan Shankaracharya, even in the temples, united all the deities and their worships. From the highest philosophical debates, as we said, to giving to even a common man living his life with stress, strife, and struggles. Such simple jewels of wisdom as we find in Bhaja Govindam and Moha Mudgara. This great master, an inspiration for millenniums, because of whom today we can understand the true import of the scriptures, as well as a culture without us even knowing, living and believing in these knowledge bits. That is the greatness of this great Acharya. From his devotional verses to his bhashyas or commentaries, he has covered the gamut of human psychology. This greatness of this great master is so important to be recognized today, where we recognize this unity, this interconnectedness. Our Pujya Gurudev, Swami Chinmayananda, lived this principle of Sri Adi Shankaracharya, and with that same missionary zeal brought that knowledge, which again became only a heritage of few scholars, but had integrated into the very grain of society by none other than the great Acharya himself. Pujya Gurudev took this knowledge worldwide in the same missionary spirit of Shankaracharya and spread this knowledge, and we are grateful to our Gurudev for having brought to us this great heritage of Shankar Nilayam, where now we have our Chinmaya International Foundation, where many scholars gather together and bring out the very subtleties of this knowledge. And from there, Chinmaya Mission spreads this knowledge to the world. And now, with the establishment of our Chinmaya University there, this message of Sri Adi Shankaracharya, we wish, like Gurudev, to take it round the world to benefit the world. We have to have that spirit of love, dedication for the entire world, and take this message of oneness, which alone can unite the world. Otherwise, in the midst of diversities, there are only conflicts, battles, wars. That message of peace comes only from this Vedantic knowledge that we are all one. Now with the university also, various research can be done, and we are grateful, ever grateful to our Gurudev,
to bring Sri Adi Shankaracharya, his teachings, his work, his love, his devotion in our hearts. And on this special occasion of Sri Adi Shankaracharya's Jayanti, we invoke the blessings of all the great masters, and this great master in our parampara, because of which today we are all blessed. May his blessings flow through us to the world around us. May his spirit of service by spreading this knowledge continue with all of us. Om Sarve Bhavantu Sukhinah, Sarve Santu Niramaya, Sarve Bhadrani Pashyantu, Ma Kaschit Dukkha Bhag Bhaved, Asato Ma Satgamaya, Tamaso Ma Jyotirgamaya, Mrityorma Amritam Gamaya. Om Purnamada Purnamidam Purnat Purnamudachyate Purnasya Purnamadaya Purnamevavashishyate. Om Shanti Shanti Shanti. Harihi Om. Shri Gurubhyo Namaha. Harihi Om.